जुषाणा सूर्यो वेदोस् ओम भूरग्नये प्राणाये स्वाहा इदमग्नये प्राणाये इदन्नमः ओम भूर्वायवे अपानाये स्वाहा इदं वायवे अपानाये इदन्नमः ओम स्वरादित्याय ज्ञानाय स्वाहा इन्द्रादित्याय ज्ञानाय इदन्नमः ओम भूर्भुवः स्वरग्नाय वादितेभ्यः प्राणापानव्यानेभ्यः इदमग्नि वायुवादितेभ्यः प्राणापानव्यानेभ्यः इदन्नमः ओम आपो ज्योतिरसो अमृतम् ब्रह्म भूर्भुवः स्वरोम् ओम यमेधं देवगणाः पितरस्योपासते तया मध्य मेधाविनं कुरुस् ओम विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्नयासुव ओम अग्नेनय सुपथाराय अस्मान् विश्वानि देव वयुनानि विद्वान् योयोद्यस्मज्जोराणवेणु भूयिष्ठान्ते नम उक्तिं विधेम ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।